वर्तमाने व्यावहारिके चान्द्रमानेन प्रभवादीनां संवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य दक्षिणायने ग्रीष्मर्तौ आषाढमासे शुक्लपक्षे पौर्णमास्यां युक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषण विशिष्टायां सर्वेषाम् आस्तिकमहाजनानां क्षेमस्थैर्यवीर्यविजयाभयायुरारोग्य समस्तदुरितोपशान्त्यर्थं समस्तमङ्गला समस्ताभ्युदयार्थं च धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् आचार्य चरणारविंद देवता प्रीत्यर्थं यावत् शक्ति ध्यानावाहनादि पूजां करिष्ये। व्योमातीतं निरंजनं नादबिन्दुकलातीतं तस्मै श्री गुरवे नमः। श्रीमदाचार्य चरणारविंदाभ्यां नमः। ध्यायामि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभां विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं श्रीमदाचार्य चरणारविंदाभ्यां नमः। आवाहयामि पुरुषये वेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः यदन्नेनातिरोहति श्रीमदाचार्य चरणारविंदाभ्यां नमः। आसनं कल्पयामि एतावानस्य महिमा अतोज्या यागश्चपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि श्रीमदाचार्य चरणारविंदाभ्यां नमः। पादारविन्दयोः पाद्यं पाद्यं समर्पयामि त्रिपादोर्धोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि श्रीमदाचार्य चरणारविंदाभ्यां नमः। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि तस्माद्विराडजायत विराजो अधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भौमिमथो पुरः श्रीमदाचार्य चरणारविंदाभ्यां नमः। मुखे आचमनीयमाचमनीयं स्नपयामि ओं आपोहिष्ठामयो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे योवशिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मारङ्गमामवो यस्य क्षजाय जिन्वथ आपो जनयथा च नः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः श्रीमदाचार्य चरणारविंदाभ्यां नमः। स्नानानन्तरम् आचमनीयमाचमनीयं समर्पयामि सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं श्रीमदाचार्य चरणारविंदाभ्यां नमः। वस्त्रकृतमुक्षतान् समर्पयामि तञ्यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्चये श्रीमदाचार्य चरणारविंदाभ्यां नमः। उपवीतार्थमक्षतान् समर्पयामि वस्त्रोपवीतधारणानन्तरम् आचमनीयमाचमनीयम् हिरण्यपात्रं मधोः पूर्णं ददाति मधव्योसानेति एकधा ब्रह्मण उपहरति एकधैव यजमान आजुस्तेजो दधाति श्रीमदाचार्य चरणारविंदाभ्यां नमः। आभरणार्थमक्षतान् समर्पयामि तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशोगस्तागश्चक्रे वाजव्यान् आरण्यान् ग्राम्याश्च ये श्रीमदाचार्य चरणारविंदाभ्यां नमः। दिव्यपरिमलगन्धान् धारयामि तस्माद्यज्ञात् सर्वहुतः ऋचः सामान् यज्ञरे छन्दागुंसि यज्ञरे तस्मात् यजुस्तस्मादजायत श्रीमदाचार्य चरणारविंदाभ्यां नमः। अक्षतान् समर्पयामि तस्मादश्वा अजायन्त एके चोभयादतः गावोः यज्ञरे तस्माज्जाता अजावयः श्रीमदाचार्य चरणारविंदाभ्यां नमः। पुष्पाणि समर्पयामि अथ नाम पूजां करिष्ये। ओं केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं हृषीकेशाय नमः ओं पद्मनाभाय नमः ओं संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। श्रीमदाचार्य चरणारविंदाभ्यां नमः। नाम पूजां समर्पयामि। यत्पुरुषं यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते श्रीमदाचार्य चरणारविंदाभ्यां नमः। धूपमाघ्रापयामि ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः श्रीमदाचार्य चरणारविंदाभ्यां नमः। दीपं दर्शयामि।
मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत श्रीमदाचार्यचरणारविन्दाभ्यां नमः। खण्डकदली फलानि निवेदयामि। नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत पद्भ्याम्भोमृद्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् श्रीमदाचार्यचरणारविन्दाभ्यां नमः। पूगीफलताम्बूलं निवेदयामि। वै बह्वश्वायै बह्वजाविकायै बहुव्रेह्यवायै बहुमाशतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपूरुषायै रजिमत्यै पुष्टिमत्यै बहुराजस्पोषायै राजास्तु वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुजदास्ते श्रीमदाचार्यचरणारविन्दाभ्यां नमः। निदोक्तकर्पूरमङ्गलनीराजनं दर्शयामि। तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्रासो विपन्यो जागृवांस विष्णोर्यत्परमं पदं राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्त्या अनन्तराजाय सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृतः भवति नान्यः पन्था अयनाय विद्यते। श्रीमदाचार्यचरणारविन्दाभ्यां नमः। वेदोक्तमन्त्रपुष्पं समर्पयामि। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। श्रीमदाचार्यचरणारविन्दाभ्यां नमः। प्रदक्षिणनमस्कारान् समर्पयामि। प्रसन्नार्घ्यं करिष्ये। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। श्रीमदाचार्यचरणारविन्दाभ्यां नमः। प्रार्थनां करिष्ये। धिपारदृश्वानं सङ्गहीनं तपोनिधिं भजे श्रीभारतीतीर्थगुरुं भद्रौघदायकं गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रीमदाचार्यचरणारविन्दाभ्यां नमः। मनोरथान् प्रार्थयामि। श्रीमदाचार्यचरणारविन्दाभ्यां नमः। छत्रचामरादि सर्वोपचारपूजाः समर्पयामि। अनया पूजया श्रीमदाचार्यचरणारविन्ददेवताः प्रीयन्ताम्।